ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरुच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु छयद्विधिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः प्राक्रीताच्छः। तत्र तेन क्रीतम् इति यत् पञ्चमाध्यायस्य प्रथमपादस्य 37 सूत्रं भवति, ततः पूर्वं छप्रत्ययस्य अधिकारो भवति इति। समीचीनं। तत्र उक्तं तेन क्रीतम् इत्यतः प्राक् छोधिः क्रियते इति। ततश्च तत्र अस्माभिः अग्रिमं सूत्रं तत्र पठितम् उगवादिभ्यो यत्। तत्र उवर्णान्ताः भवन्ति ये शब्दाः तेभ्यः, गवादिगणे पठिताः च भवन्ति ये शब्दाः तेभ्यः च तत्र यत् प्रत्ययः भवति। अयञ्च औत्सर्गिकस्य छप्रत्ययस्य अपवादः भवति। अयमपि तेन क्रीतम् इत्यतः पूर्वं, नाम अयं यत् अयं यत् प्रत्ययः एतेन सूत्रेण यः विधीयते सोऽपि तेन क्रीतम् इत्यतः पूर्वम् अधिक्रियते इति कृत्वा अस्य प्रकरणस्य छयद्विधिप्रकरणम् इति नामकरणम् उच्यते। अपि च तत्र छप्रत्ययस्य अपवादः अयं यत् इति तु उक्तमेव। तदनन्तरम् अस्माभिः नाभिनभं च इति गणसूत्रं पठितं। नाभिः इत्यस्य स्थाने नभ इति आदेशः भवति प्राक्रीतीयेषु अर्थेषु। तत्र नभ्यः अक्षः नाभये हितम् इति विग्रहे नाभिः शब्दात् यत् प्रत्ययः, अपि च नाभिः इति शब्दस्य स्थाने नभः इति आदेशः नभ्यः इति रूपं तत्र अस्माभिः साधितं। नभ्यम् अञ्जनम् इति च उदाहरणान्तरं तत्र अस्माभिः साधितं। तदेव अत्र उदाहरणद्वये अपि नभ्यं नभ्यः इति उदाहरणद्वये अपि तत्र चक्ररथस्य मध्ये विद्यमानः छिद्रविशेषः यत्र अक्षदण्डः प्रवेश्यते, यद् कारणेन रथः गतिमान् भवति, अग्रे च सरति, सः भागविशेषः, सः छिद्रविशेषः अत्र नाभिशब्देन विवक्षितः वर्तते। मनुष्य अथवा प्राणिनां शरीरस्थः यः नाभिः भवति सः तु नाभिः अत्र न विवक्षितः इति तत्र भाष्यस्य प्रामाण्यमादाय व्याख्यात्र विषयः स्पष्टीकृतः। ततः तत्र गणसूत्रान्तरम् अस्माभिः पठितं शुनस्सम्प्रसारणं वा दीर्घत्वं, शुनस्सम्प्रसारणं वा च दीर्घत्वम् इति। नाम श्वन् इत्यस्य सम्प्रसारणं भवति, नाम अत्र विद्यमानस्य वकारस्य स्थाने सम्प्रसारणं भवति। अपि च सम्प्रसारणानन्तरं, नाम सम्प्रसारणविधानेन लब्धः भवति यः उकारः, तस्य विकल्पेन दीर्घविधानम् अपि भवति। अतः शुने हितं शून्यम् इत्यपि भवति, शुणम् इत्यपि भवति इति रूपम् अस्माभिः तत्र साधितं। ततः परम् ऊधसोनङ् इति गणसूत्रान्तरम् अस्माभिः पठितं, गवादिगणसूत्रान्तरं। तत्र ऊधसे हितम् इत्यस्मिन् अर्थे तत्र यत् प्रत्ययः भवति प्रकृतेः च अनादेशः भवति। अयञ्च ङिदादेशः इति कृत्वा ऊधस् इति प्रकृतेः यः अन्त्यः सकारः तस्य स्थाने एव अयम् आदेशः भवति इत्यर्थः। तदनन्तरं वयं सूत्रं पठितवन्तः कम्बलाच्च संज्ञायां। कम्बल इत्यस्मात् शब्दात् संज्ञायां गम्यमानायां यत् इति प्रत्ययः भवति प्राक्रीतीयेषु अर्थेषु गम्यमानेषु। अतः तत्र कम्बलाय हितं कम्बल्यम् इति रूपम् अस्माभिः साधितं। कम्बल्यम् ऊर्णापलशतम् इति तस्य नाम ऊर्णापलशतम् इत्यस्य कम्बल्यम् इति विशेषणत्वेन उदाहरणं तद्धितान्तम् अस्माभिः साधितं।
संज्ञायामेव इदं संज्ञा यत्र गम्यमाना न भवति तत्र तु कम्बलीया ऊर्णा इत्युच्यते। अतः कम्बलीया इत्येव रूपं तत्र अस्माभिः साधितं। तत्र तस्मै हितमित्यनेन छप् प्रत्ययान्तम् इति एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् अस्माभिः दृष्टा। सा च एवम् आसीत्। आम्, तदेव कम्बलाच्चेति सूत्रविषये एव आसीत्। कम्बलशब्दात् यत् स्यात् प्राक्रीतीयेष्वर्थेषु संज्ञायामित्यर्थः। कम्बल्यम् ऊर्णापलशतम् इति कम्बलाय हितमित्यर्थः इत्येवं तत्र छयद्विधिप्रकरणस्य अस्य तत्र अस्माभिः प्रथमः पाठः गतपाठः एषः पठितः। अधुना तावत् द्वितीयः पाठः छयद्विधिप्रकरणस्य अस्य अत्र भवति आरब्धः। अस्मिन् द्वितीये पाठे तत्र वयं सर्वादौ सूत्रं पठिष्यामः। अग्रिमं सूत्रं पठिष्यामः। पठन्तः स्मः सूत्रं तच्च एवं विभाषा हविरपूपादिभ्यः इति। अस्मिन् सूत्रे तत्र द्वे पदे स्तः। विभाषा इत्येकं, ततश्च हविरपूपादिभ्यः इति अपरं। विभाषा इति प्रथमान्तं भवति। हविरपूपादिभ्यः इति तु पञ्चमी विभक्तेः बहुवचनान्तं भवति। तत्र हविरपूपादिः नैव तत्र विग्रहः एवम् उच्यते। हविश्च अपूपादयश्च हविरपूपादयः तेभ्यः हविरपूपादिभ्यः। अपूपादयः इत्यत्रापि विग्रहः वक्तव्यः बहुव्रीहिद्वारा, बहुव्रीहिसमासद्वारा। तत्र अपूपः आदिः येषां ते अपूपादयः इत्येवं रीत्या तत्र विग्रहः उच्यते। तेभ्यः हविरपूपादिभ्यः। हविश्च अपूपादयश्च हविरपूपादयः तेभ्यः हविरपूपादिभ्यः इति उक्तमेव। उगवादिभ्यो यत् इत्यस्मात् सूत्रात् औत्सर्गिकस्तु न छप् प्रत्ययस्य तत्र अपवादः यत् इति अनुवर्तते। गतपाठे मया कदाचित् यत् इत्यपि औत्सर्गिकः एव इति न औत्सर्गिकस्तु छप् प्रत्ययः एव अत्र वर्तते। यत् इति तस्य औत्सर्गिकस्य अपवादः वर्तते, यथा सर्वत्र भवति तद्वदेव, परन्तु अस्यापि अधिकारः समानरूपेण अग्रे गच्छति। तेन क्रीतमित्यतः पूर्वं गच्छति इति तु सः विषयः अस्माभिः पार्थक्येन तत्र पठितः ज्ञातः। ततः तत्र अस्माभिः प्रकृते प्राक्रीताच्छः इत्यस्मात् छ इत्यस्यापि अनुवर्तनं स्वीकर्तव्यं। यतोहि विभाषा इति उच्यमानं वर्तते। विकल्पेन यत् प्रत्ययः भवति तर्हि पक्षे छप् प्रत्ययोपि भवति इति अवगन्तव्यं। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तथिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। तत्र सूत्रार्थः उच्यमानः वर्तते व्याख्यात्र पश्यन्तु। हविर्विशेषवाचिभ्यः अपूपादिभ्यः प्राक्रीतीयेषु अर्थेषु अपूपादिभ्यश्च च अपि तत्र वर्तते। यद्वा स्यात् इत्यर्थः। अर्थात् यत् इति प्रत्ययः वा अर्थात् विकल्पेन स्यात् भवति इति अर्थः सूत्रस्य। तर्हि यत् प्रत्ययः भवति विकल्पेन भवति। तत्र पक्षे छप् प्रत्ययः अपि तत्र उच्यते इति भावः। समीचीनम्। अतः तत्र आमीक्ष्यन् दधि इति उदाहरणम् आदौ साध्यते। अत्र हविशब्दः पूर्वं यः गृहीतः तेन हविशब्दस्य स्वं रूपं न गृह्यते, परन्तु हविवाचकाः शब्दाः तत्र गृह्यन्ते।
तत्र अमीक्षा इति हविर्वाचकः शब्दः भवति। सम्यक्। तत्र कथयति आमीक्ष्यं दधीति, मूले उक्तम् आमीक्ष्यं दधी। तत्र आमीक्षीयम् इति नाम आमीक्ष्यम् इति एकं रूपं साधनीयं यत् प्रत्ययपक्षे। छप् प्रत्ययपक्षे तु आमीक्षीयम् इति रूपं च साधनीयं वर्तते। आदौ आमीक्ष्यम् इति साधयामः यत् प्रत्ययद्वारा। तत्र कथयति आमीक्षायै हितम् इत्यर्थः। सम्यक्। नाम इदं दधि आमीक्षायै हितं वर्तते इति। तर्हि आमीक्षा नाम का तत् कथयन्नस्ति अग्रे व्याख्यातः। कथयति तप्ते पयसि नाम उष्णं पयः अर्थात् क्षीरं यद्भवति तस्मिन् दध्नि निक्षिप्ते सति यदि वयं दधि स्थापयामः, दधिनिक्षेपं यदि कुर्मः, यद् घनीभूतं निष्पद्यते, घनीभूतं नाम दृढं यद् निष्पद्यते, सा आमीक्षा इत्युच्यते। भाषान्तरे पनीर् इत्यपि कथयन्ति। सा आमीक्षा इत्युच्यते। एवं खलु। अतः तस्यै आमीक्षायै हितं यद्भवति तद् आमीक्ष्यं भवति। आमीक्षा इति शब्दात् यत् प्रत्ययः तस्य य अवशिष्यते, यस्य इत्यनेन आलोपः भवति। आमीक्ष्य आमीक्ष्य सु अम्पूर्वरूपम् आमीक्ष्यम् इति तत्र सिद्ध्यति। समीचीनम्। पक्षे छप् प्रत्ययः अपि भवति इत्युक्तं खलु। तर्हि छप् प्रत्ययपक्षे तत्र आमीक्षीयम् इति रूपं भवति। तत्र आमीक्षा इत्यस्मात् शब्दात् छप् प्रत्ययः, छ इत्यस्य स्थाने इ आदेशः आमीक्षा इय, पुनः तदेव यस्य इत्यनेन आलोपः आमीक्षा आमीक्षीय आमीक्षीय सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं च विधाय आमीक्षीयम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः एतत्तु हविर्वाचकस्य उदाहरणम् इदं प्रदत्तं। समीचीनम्। इदानीं तत्र अपूपादिगणे पठितेभ्यः शब्देभ्यः उदाहरणम् अस्ति। समीचीनम्। अतः वयम् अत्र उदाहरणस्य दर्शनात् पूर्वम् अपूपादिगणे के शब्दाः पठिताः वर्तन्ते तान् शब्दान् अपि सकृत् एकवारं पठामः। यद्यपि पूर्वमेव पठनीयाः आसन्, अस्तु अधुना पठामः। श्रूयन्ताम् अपूप, तण्डुल, अभ्युष, अभ्यूष, अभ्योष, अवोष, अभ्येष, पृथुक, ओदन, सूप, पूप, किण्व, प्रदीप, मुसल, कटक, कणवेष्टक, इर्गल, अर्गल। एकं गणसूत्रमपि वर्तते। अन्नविकारेभ्यश्च यूप, स्थूण, दीप, अश्व, पत्र। एते शब्दाः अपूपादिगणे पठिताः वर्तन्ते। तत्र उदाहरणं ददाति। पुरोडाश्यास्तण्डुलाः पुरोडाशीयाः नैव एतत्तु हविर्वाचकस्य एव वर्तते। अपूपादीनां तु उदाहरणम् अग्रे दास्यति। एवं खलु। तर्हि पूर्वं हविर्वाचकस्य एकम् उदाहरणं साधितम् अस्माभिः विकल्पेन किम् आमीक्ष्यम् आमीक्षीयम्। इदानीं हविर्वाचकस्य एव उदाहरणान्तरम् इदं भवति किम् पौरोडाश्याः अथवा पुरोडाशीयाः एते तण्डुलाः तदेव। तर्हि कथं विग्रहः पुरोडाशाय हिताः एवं रीत्या तत्र विग्रहः कर्तव्यः। तर्हि तत्र पुरोडाशाय हिताः इत्यस्मिन् अर्थे अत्र आदौ यत् प्रत्ययः पुरोडाश यत् तत्र यति परतः यस्य इत्यनेन शकारोत्तरवर्तिनः अकारस्य लोपः पुरोडाश्य जसि सति प्रथमविभक्ते बहुवचने सति पुरोडाश्याः इति रूपं भवति। यतः मूलशब्दः पुरोडाश्य इति अकारान्तः खलु सम्पद्यते। अतः पुरोडाश्याः इति रूपं तत्र भवति सिद्धम्। समीचीनं। ततः
पक्षे छप्रत्ययपक्षे पुरोडाशीयाः इत्यपि रूपं भवति। पुरोडाश छ तस्य स्थाने इ आदेशः पुरोडाशीयाः इति भवति। समीचीनम्। इदानीम् अपूपादिगणे पठितेषु शब्देषु एकं शब्दमादाय उदाहरन् अस्ति। किम्? अपूप्यम्, अपूपीयं। कथं विग्रहः? अपूपाय हितं यद्भवति, यत्किमपि नाम अपूपस्य निर्माणक्रियायाम् अथवा निर्माणे यत्किमपि हितं भवति तद् अपूप्यम् इत्यपि भवति, अपूपीयम् इत्यपि भवति। तर्हि तत्र अपूप इत्यस्मात् शब्दात् यत् प्रत्यये अपूप्यम् इति रूपं भवति, छप्रत्ययपक्षे तु अपूपीयम् इति प्रयोगः भवति इत्यर्थः। सम्यक्। ततः तत्र अस्मिन् सूत्रे एतावानेव विशेषः। भवन्तः तत्र अपूपादिगणे पठिताः ये अन्ये शब्दाः तानपि आदाय रूपाणाम् अत्र सिद्धिं कर्तुं शक्नुवन्ति। भवतु। आम्, अग्रे सूत्रं वर्तते तस्मै हितम् इति। अत्र तस्मै इति चतुर्थ्यन्तं वर्तते। तच्छब्दस्य चतुर्थीविभक्तेः एकवचनान्तं वर्तते। हितम् इति प्रथमान्तं नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा अपि च औत्सर्गिकः छप्रत्ययः अपि अत्र अनुवर्तते। यदि शब्दः तत्र उकारान्तः वर्तते अथवा गवादिगणे पठितः वर्तते तर्हि यत् प्रत्ययस्यापि अत्र सम्बन्धः भवति तदपि स्मर्तव्यं। सम्यक्। कथयति अग्रे। अस्मिन् अर्थे चतुर्थ्यन्तात्, व्याख्यातारं पश्यन्तु। अस्मिन् अर्थे चतुर्थ्यन्तात् इति अर्थः कुतः लब्धः? यतः स्मृतानां प्रथमाद्वा इति नियमानुसारेण सूत्रे अस्मिन् प्रथमं पदं तस्मै इति चतुर्थ्यां वर्तते। उच्यते अस्मिन् अर्थे चतुर्थ्यन्तात् यथा विहितं प्रत्ययाः स्युः, नाम यथा विहितं प्रत्ययाः अत्र भवन्ति इति। समीचीनं। तर्हि तत्र उदाह्रियते। वत्सेभ्यः हितः वत्सीयो गोधुक् इति। वत्सेभ्यः हितः अयं गोधुक्। हितशब्दः विशेषनिघ्नः, अतः हितं, हिता, हितः सर्वेषु अपि लिङ्गेषु विशेष्यानुसारं प्रयोक्तुं शक्यते। तस्मै हितम् इत्यत्र तु सामान्यतया नपुंसकं प्रयुक्तं। सम्यक्। एवं तर्हि वत्सेभ्यः हितः वत्सीयो गोधुक् इत्युच्यते। तर्हि तत्र वत्स् इति शब्दात् तदेव छप्रत्ययः भवति। यतः अयम् उकारान्तः नास्ति वत्स शब्दः, न च अयं गवादिगणे पठितः वर्तते। अतः अस्मात् शब्दात् छप्रत्ययः भवति औत्सर्गिकः। अतः वत्स छ तस्य स्थाने इ आदेशः, यस्य चैतन्येन अकारलोपः वत्स ईय वत्सीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति वत्सीयः इति च रूपं तत्र भवति सिद्धं। सम्यक्। कथयति अस्य उदाहरणस्य अर्थं कथयन् अस्ति। गोधुक् अर्थात् गवां दोहनं, गवां दोहः गोधुक् इत्यपि उच्यते। छेरूपम् इत्युक्त्वा अस्य उदाहरणस्य अर्थं विशदीकरोति व्याख्याता। पश्यन्तु किं कथयति। यो गोधुक् नाम यः गवां दोहनं, यद् गवां दोहनं वत्सेभ्यः पयस्सिष्ट्वा दोग्धि स एवमुच्यते। गोधुक् नाम गोदोहनम् इति न, गवां दोग्धा गोधुक् इति। गवां दोग्धि इति गोधुक्। गो उपपदत्वात् दुह इति धातोः क्विपि सति इदं रूपं गोधुक् चर्त्वेन, वैकल्पिकचर्त्वेन गोधुक् इत्यपि स्यात् रूपं। नाम यः गोधुक् नाम यः गोदोहनस्य कर्ता वर्तते, वत्सेभ्यः पयश्शिष्ट्वा, वत्साः गोशावकाः इत्यर्थः, पयश्शिष्ट्वा नाम तैरपि पातव्यं वर्तते, सर्वं न निष्कासनीयं वर्तते। दोग्धि एवं रीत्या
दोहनं करोति स एवमुच्यते। सः कः? वत्सीयः गोधुक् इति उच्यते। समीचीनम्। अर्थात् वत्सेभ्यः हितः वर्तते इत्यर्थः। अयं गोधुक्, अतः अयं गोधुक् वत्सीयः वर्तते इति भावः। अस्तु, इदानीं तत्र उगवादिभ्यो यत् इति सूत्रपठनवेलायाम् उकारान्तस्य अपि च गवादिगणे पठितस्य च उदाहरणम् अग्रे वक्ष्यते इति उक्तं खलु। तद् अधुना अत्र उच्यमानं वर्तते, अर्थम् उक्त्वा कथयन् अस्ति। तर्हि तत्र उच्यते अग्रे उदाहरणं शङ्कव्यं। कथयति? शङ्कवे हितम् इत्यर्थः इत्या उदाह्रियते। तत्र शङ्कुः नाम तदेव प्रकोष्ठेषु अस्माकं वस्त्राणाम् आलम्बनाय अवलम्बनाय स्थापितः काष्ठदण्डविशेषः भित्त्यादिषु सः शङ्कुः इति शब्देनापि व्यवह्रियते। अस्तु, तर्हि तत्र शङ्कवे हितम् इत्यर्थः इति उक्त्वा अग्रे कथयति ओरणान्तत्वाद् यत्, नाम तदेव उगवादिभ्यो इत्यनेन सूत्रेण यत् इति प्रत्ययो भवति। अतः शङ्कु य गुणः, शङ्को य, तदनन्तरम् अयादेशः शङ्कय्य नैव ओर्गुणः इत्यनेन गुणः शङ्को य, एवम् अवादेशः वान्तो यि प्रत्यय इत्यनेन, एवं खलु। अतः शङ्कव् य शङ्कव्य सु अम्पूर्वरूपं च विधाय शङ्कव्यम् इति रूपं सिद्धं भवति। इदानीं गवादिगणः अस्माभिः पूर्वं दृष्टः, तत्र एकं शब्दमादाय व्याख्याति किं गव्यमिति। तर्हि तत्र विग्रहं करोति गोभ्यः हितं तृणादिकम् इत्यर्थः। कथयति अग्रे गवादिलक्षणो यत्, नाम अत्र गवादिलक्षणः यत् वर्तते, अर्थात् तदेव उगवादिभ्यो यत् इत्यनेन सूत्रेण एव तत्र यत् इति प्रत्ययः भवति इत्यर्थः। अतः तदेव गो य वान्तो यि प्रत्यये गव य गव्य सु अं पूर्वरूपं च विधाय गव्यम् इति रूपं सिद्धं भवति। सम्यक् इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। समीचीनम्। ततः अग्रिमं सूत्रं वयं प्रविशामः, अग्रिमं सूत्रं पठामः। नैव ततः पूर्वमेकम् उदाहरणम् अस्ति मूले। शङ्कवे हितं शङ्कव्यं दारु इति तु साधितं, नाम इदं दारु शङ्कव्यं वर्तते, अर्थात् शङ्कोः कृते हितं वर्तते। अस्तु, अग्रे आगच्छन्तु। गव्यं साधितम्, अन्तिममेकम् अवशिष्टं किं? हविष्यं। कथयति? हविषे हितमित्यर्थः। हविश्शब्दः गवादिः, नाम हविष इति शब्दः गवादिगणे पठितः वर्तते। अतः अत्र हविष इति शब्दात् तदेव तस्मै हितम् इत्यस्मिन् अर्थे, तत्र हविषे हितम् इत्यस्मिन् अर्थे इत्यर्थः। तत्र उगवादिभ्यो इत्यनेन सूत्रेण यत् प्रत्ययः भवति। अतः हविष य हविष्य, ततः तत्र वस्तुतः तस्मै हितम् इत्यनेन एव यत् प्रत्ययः वक्तव्यः, परन्तु तस्मिन् अर्थे परन्तु तद् पूर्वं तेभ्यः शब्देभ्यः यदेव विहितः इति पूर्वं सूचितम् इति कृत्वा अस्मिन् अर्थे यत् प्रत्ययः अत्र वक्तव्यः इति वक्तव्यम्। आम्, तर्हि हविष य मेलनेन हविष्य सु अं पूर्वरूपं च विधाय हविष्यम् इति रूपं सिद्धं भवति। सम्यक्। अग्रे उच्यते हविश्शब्दः गवादिः। अग्रे कथयति विभाषा हविरपूपादिभ्यः इति सूत्रं खलु पठितं, तत्रापि हविश्शब्दः श्रूयते खलु। हविरपूपादिभ्यः, तत्र हविस् इति एव शब्दः वर्तते, पश्चात् तस्य षत्वादिकं भवति। कथयति इत्यत्र तु हविर्विशेषवाचिनामेव ग्रहणं व्याख्यानात्, नाम तत्र विभाषा हविरपूपादिभ्यः इत्यनेन यत् प्रत्ययः विधीयते, पुनः पक्षे च प्रत्ययोपि विधीयते। अतः तत्र यत् प्रत्ययस्तु अस्ति एव, परन्तु च प्रत्ययोपि भवतु इति चेत् तथा न। यतोहि तत्र हविश्शब्दः न स्वरूपपरः,
अर्थपरः, तस्य पर्यायपरश्च, नाम तस्य पर्यायशब्दाः एव तत्र गृह्यन्ते, यथा पुरोडाश, आमीक्षा इत्यादयः यथा अस्माभिः गृहीताः एव तथा। समीचीनं। ततः तत्र कथयति कुतः व्याख्यानात्, नाम व्याख्यानं कथं प्रयोगानुरोधेन लक्ष्यानुरोधेन भवति। हविष् इति शब्दात् छप् प्रत्ययः नापेक्षितः। यदि तत्र स्वरूपपरः हविष् शब्दोऽपि गृह्येत हविरभूपादिभ्यः इत्यत्र, तर्हि तु तत्र किमपि तदेव हविषीय इत्यपि अनिष्टं रूपं स्यात्, तत्तु नापेक्षितं। हविष्यम् इत्येव रूपम् अपेक्षितम् इति कृत्वा तत्र तस्य विशेषेण गवादिगणे पाठः कृतः इति भावः। समीचीनम्। अपि च गवादिगणे पाठः एव ज्ञापयति किं, यत् विभाषाः विरभूपादिभ्यः इत्यत्र हविष् शब्दस्य स्वरूपं न गृह्यते, परन्तु तस्य पर्यायशब्दाः तत्र गृह्यन्ते इति भावः। अर्थग्रहणं तत्र क्रियते इति। अर्थग्रहणात् तदर्थे ये अन्ये शब्दाः वर्तन्ते तेऽपि शब्दाः तत्र स्वीक्रियन्ते इति भावः। समीचीनम्। इति एतावान् विशेषः विभाषाः विरभूपादिभ्यः इत्यस्मिन् सूत्रे भवति। अधुना वयम् अग्रे सूत्रान्तरं पठन्तः स्मः। अग्रिमं सूत्रं पठन्तः स्मः। तच्च वर्तते एवं शरीरावयवाद्यत् इति। समीचीनं। सूत्रे शरीरावयवात् इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं वर्तते। ततः यत् इति द्वितीयं पदं वर्तते, प्रथमा विभक्तेः एकवचनान्तं पदं तद्भवति। समीचीनं। तर्हि प्रकृतसूत्रं प्रति तत्र तस्मै हितम् इत्यर्थानुवर्तनं भवति। प्रत्ययः परश्च ज्ञां प्रातिपदिका तथिताः समर्थानां प्रथमाद्वा, अपि च यथा योग्यं छयतोः अपि अत्र अनुवर्तनं भवति। सम्यक्। आम्। तर्हि सूत्रार्थः उच्यते व्याख्यात्र कथमुच्यते तत्सकृत अवलोक्यताम्। शरीरावयवविशेषवाचकात्, शरीरावयवविशेषवाचकः यः शब्दः वर्तते तस्मात् कीदृशात् चतुर्थ्यन्तात् इत्युच्यते। यतः शरीरावयवात् इति पञ्चम्यन्तं वर्तते खलु मूले, तस्य विग्रहः कथं शरीरस्य अवयवः शरीरावयवः, तस्मात् शरीरावयवात्। समीचीनं। पुनः पश्यन्तु सूत्रार्थं। शरीरावयवविशेषवाचकात् चतुर्थ्यन्तात् हितम् इत्यर्थे यत् स्यादित्यर्थः। नाम हितम् इत्यस्मिन् अर्थे यत् इति प्रत्ययो भवति इति। छस्यापवादः च प्रत्ययस्य अयम् अपवादो भवति इति भावः। सम्यक्। तर्हि तत्र आम् उदाहरणमुच्यते। उदाहरणं साधनीयं वर्तते अस्माभिः। मूले पश्यन्तु दन्त्यं। तर्हि कथं विग्रहः? दन्तेभ्यः हितम् इति विग्रहः तत्र कर्तव्यः। अतः दन्तशब्दात् तत्र यत् इति प्रत्ययः। सम्यक्। तस्मै हितम् इत्यस्मिन् अर्थे यत् प्रत्ययः अत्र उक्तः वर्तते। सत्यं, सूत्रेण एव तत्तु साक्षात् उच्यमानं वर्तते। आमां। तर्हि छप् प्रत्ययः न, प्रकृते छप् प्रत्ययस्य अपवादः यदेव भवति। सम्यक् सम्यक्। मया पूर्वं छः अनुवर्तेत, परन्तु तस्य बाधः भवति अत्र तावदेव। अतः एतेन यत् प्रत्ययस्य दन्त इत्यस्मात् तस्मै हितम् इत्यस्मिन् अर्थे यत् प्रत्ययः तस्य य अवशिष्यते। दन्त य। तकारोत्तरवर्तिनः यः उत्तरवर्ती यः अकारः तस्य लोपः भवति। दन्त य दन्त्य। तदनन्तरं सु, ततः अं पूर्वरूपादिकं च विधाय दन्त्यम् इति रूपं तत्र भवति सिद्धं। सम्यक्। द्वितीयम् उदाहरणं तत्र उक्तं कण्ठ्यं। कथं विग्रहः? कण्ठाय हितं कण्ठ्यं। तर्हि तत्र कण्ठ इत्यस्मात् शब्दात् यत् इति प्रत्ययः भवति। अनेनैव सूत्रेण केन? शरीरावयवाद्यत्। सम्यक्।
कण्ठ य अकारस्य लोपः कण्ठ्या सु अम्पूर्वरूपं च विधाय कण्ठ्यम् इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः तत्र अग्रिमम् उच्यते वार्तिकं। तत्र वार्तिकम् अस्ति एकं मूले पश्यन्तु, नस् नासिकायाः इति। नाम यत् प्रत्ययः यदा परतः भवति तदा नासिका इत्यस्य शब्दस्य स्थाने नस् इति आदेशः भवति। सम्यक्। कथयति नासिकायै हितमित्यर्थः। तत्र कथयति पद्दन्नो मास् नषदन् नाम इति नस्, नाम अनेन सूत्रेण नासिका शब्दस्य स्थाने नस् इति ग्रहणं भवति। एवं खलु? अस्तु, सद्यः व्याख्यातुः एव शृणुमः। तर्हि नस् य नासिकायै हितम् इति खलु विग्रहः। नासिकाशब्दस्य स्थाने नस् इति आदेशः। पद्दन्नो मास् हृन्नषदन्, यथा तत्र नस् इति अपि पठितः खलु एकः स्थानी, स च नासिका इति शब्दस्य स्थाने भवति। एवं किल? कथितः स्थानी तत्र वर्तते अयम् इति चेत् पद्दन्नो पद् दत् नस् तृतीयः एव आदेशः एषः वर्तते। एवं खलु? पाददन्तनासिका, आम्, नासिका शब्दस्य स्थाने एव च भवति। समीचीनं समीचीनम्। अस्तु, व्याख्याता कथयति पद्दन्नो मास् इत्यनेन नस् आदेशः भवति। तर्हि किमुच्यते? नस् य, एषा स्थितिः लभ्यते। नस् य इत्यवस्थायां तदेव नस्य सुप्रत्ययः सस्य रुत्वे विसर्गे सति नस्यम् इति रूपं तत्र भवति सिद्धम्। समीचीनं। तत्र व्याख्याता कथयति प्रभृतिग्रहणस्य प्रकारार्थत्वात्। एवं खलु? नासिकायै हितम्, एवं खलु? तर्हि तत्र नाम शसादि शस्प्रभृतिषु इत्युक्तं खलु? तत्र अस्माभिः पद्दन्नो मास् इत्यत्र सूत्रे सिद्धान्ततया अपि प्रतिपादितं यत् प्रभृतिग्रहणं प्रकारार्थत्वाय वर्तते। आरम्भार्थः तत्र प्रभृतिशब्दः नास्ति, अपि तु प्रकारार्थः वर्तते। नाम शस् इति एतादृशाः यदि प्रत्ययाः अग्रे भवन्ति तर्हि अत्र नासिकाशब्दवस्तु नासिकायै हितमिति विग्रहं कुर्मः। अतः अत्र नासिकायै इत्यत्र तु चतुर्थी विभक्तिः अस्ति। चतुर्थी विभक्तेः एकवचनमस्ति ङे। सा तु शसादिषु अन्तर्भवत्येव। तर्हि तस्मिन् परतः नस् इति आदेशः वक्तव्यः खलु? एवं खलु? अथवा यति परतः नस् आदेशः तर्हि तु प्रभृतिग्रहणस्य प्रकारार्थत्वस्य प्रतिपादनस्य अथवा स्मरणस्य अत्र प्रयोजनं स्यात्। नाम यति परतः अत्र नस् आदेशः इति यदि अस्ति तर्हि सम्यक्। तर्हि मूले यदुक्तं किं नस् नासिकायाः, तत् किमर्थमुच्यते? यदि पद्दन्नो मास् इत्यनेन सूत्रेण एव नासिका इति शब्दस्य स्थाने नस् इति आदेशः भवति सिद्धः, तर्हि इदं वार्तिकं कुतः? तत्र व्याख्याता किमपि कथयन्नस्ति। भाष्ये तु नासिकायाः यत्तस् क्षुद्रेषु नस् इति पठितम्। नाम यत् तस् अपि च क्षुद्र एते शब्दाः यदा परतः भवन्ति तदा नासिका इति शब्दस्य स्थाने नस् इति आदेशः भवति इति भाष्ये उक्तं वर्तते। नाम यत् प्रत्यये परतः तस्यैव वस्तुतः सङ्ग्रहत्वेन इदं वचनम् अत्र ग्रन्थकारेण मूले
उक्तं वर्तते नस्नासिकायाः वस्तुतः तत् समग्रं वार्तिकम् इत्थं भवति नासिकाया यत्तस् क्षुद्रेषु नस् नाम यत् प्रत्यये परतः तस् प्रत्यये परतः क्षुद्रशब्दे च परतः नासिकाशब्दस्य स्थाने नस् इति आदेशो भवति इति अभिप्रायः सम्यक् वस्तुतस्तु पद्दन्वमास् इत्यनेन एव सिद्ध्यति यत्र न सादेशः इति व्याख्यात्रा उच्यमानं वर्तते सम्यक् आम् अस्मिन् सूत्रे तावत् एतावानेव वर्तते विशेषः एवं किल ततः आम् अग्रे रूपं साधनीयं वर्तते खलु किं नाभ्यं तत्र विग्रहं प्रदर्शयन् अस्ति किं कथयति पश्यन्तु नाभये हितम् इत्यर्थः नाभेः कृते यत् हितकरं भवति तत् नाभ्यम् इति भवति तर्हि नाभिः इति चतुर्थन्तात् शरीरावयवाद्यत् इत्यनेन यत् इति प्रत्ययः भवति समीचीनं तर्हि नाभि यस्य इत्यनेन इकारस्य लोपः भवति नाभु नाभ्य सु अं पूर्वरूपं च विधाय नाभ्यम् इति रूपं तत्र भवति सिद्धं सम्यक् ततः तत्र अग्रे कथयति नाभिरत्र शरीरावयवः नाम शरीरस्य एव अवयवभूतः अत्र नाभिः इति ग्राह्यम् कथयति रथावयवत्वे तु नभादेश उक्तः रथावयवत्वे सति तु नाभिनभञ्च इत्यनेन सूत्रेण तत्र नभः इति आदेशः अकारान्तः उक्तः एव सम्यक् इति अत्र अस्मिन् उदाहरणे एतावान् विशेषो वर्तते सम्यक् तत्र अग्रिमं सूत्रमिदानीम् आरभते परन्तु पञ्चमाध्यायस्थं नेदं सूत्रम् इदं सूत्रं तु तत्र षष्ठाध्यायस्थं भवति पश्यामः प्रायः शीर्षण्यः इति यद् उदाहरणमग्रे साधनीयं वर्तते तस्मिन् उदाहरणे अस्य प्रयोजनं वर्तते यद्यपि शीर्षण्यः इत्यस्य सम्बन्धः शरीरावयवाद्यत् इत्यनेन सूत्रेण सहापि वर्तते सम्यक् अस्तु सूत्रम् एव आदौ आरभामहे तत्र शीर्षण्यः इत्यस्मिन् प्रयोगे तत्र तस्य यत्र अपेक्षा भविष्यति तत्र द्रक्ष्यामः सूत्रं वर्तते ये च तद्धिते इति तत्र ये इति सप्तम्यन्तं भवति सप्तमी विभक्तेः एकवचनान्तं भवति च इति अव्ययपदं भवति तद्धिते इति तद्धित इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं भवति सम्यक् तत्र उच्यते पश्यन्तु षष्ठाध्यायस्य प्रथमपादस्य एकषष्टितममिदं सूत्रमित्युक्तं खलु प्रकृतसूत्रं प्रति शीर्षंश्छन्दसि इत्यस्मात् सूत्रात् शीर्षन् इति अनुवर्तते सम्यक् तदेव कथयन्नस्ति व्याख्याता शीर्षन्नादेश इति कथयति शीर्षन् छन्दसि इत्यतः तदनुवृत्तिरिति भावः नाम ततः तस्मात् सूत्रात् शीर्षन् इति अत्र अनुवर्तते इति भावः सम्यक् अन्यः सूत्रार्थस्तु अत्र सूत्रे एव सन्निहितः वर्तते समीचीनं मूले पश्यन्तु सूत्रार्थं पश्यन्तु किमुक्तं यादौ तद्धिते परे ये इति तत्र सप्तमी किल वर्तते अतः तदादिविधिः तत्र प्रवर्तते अतः अयं सूत्रार्थः लभ्यते यादौ तद्धिते परे अर्थात् यकारादौ तद्धिते परे नाम यकारः य आदिः अस्ति यस्य तादृशे तद्धिते परे शिरश्शब्दस्य नाम शिरस् इति सकारान्तशब्दः नपुंसकलिङ्गे यः भवति तस्य शब्दस्य शीर्षन्नादेशः स्यात् नाम शीर्षन् इति आदेशो भवति इत्यर्थः सम्यक्
तर्हि तत्र उदाह्रियते शीर्षण्यः इति कथयति। व्याख्यातारं पश्यन्तु। शिरसे हितम् इत्यर्थः। शिरसे हितम् इति अर्थो भवति, तत्र विग्रहः भवति। कथयति शरीरावयवाद्यति नाम शरीरावयवाद्यत् इत्यनेन सूत्रेण यत् प्रत्ययः भवति। का स्थितिः? शिरस् या अग्रे कथयति शीर्षन्नादेशे नाम शिरस् इत्यस्य स्थाने तत्र शीर्षन् इति नकारान्तः आदेशः भवति। शीर्षन् य। तदनन्तरं शीर्षन् य इत्यवस्थायां नस्तद्धिते इत्यनेन टिलोपः खलु प्राप्तः भवति। अतः तत्र उच्यते ये चाभावकर्मणोः इति प्रकृतिभावान् न टिलोपः। एतेन प्रकृतिभावो भवति, अतः टिलोपोऽपि तत्र न भवति। सम्यक्। अतः तत्र शीर्षन् य शीर्षन् तदनन्तरं अट्कुवाङ्मं व्यवायेपि इत्यनेन णत्वं खलु भवति। शीर्षणु य शीर्षण्य सुप्रत्ययः सस्य ऋत्विसर्गे सति शीर्षण्यः इति रूपं सिद्धं भवति इत्यर्थः। अग्रे प्रत्युदाहरणं प्रस्तौति। तद्धिते किं नाम ये च तद्धिते इत्यस्य सूत्रस्य प्रत्युदाहरणं तत्र प्रस्तूयमानं वर्तते तत्र ग्रन्थकारेण। तद्धिते किं? शिर इच्छति, शिरस्यति। नाम तद्धिते प्रत्यये परतः एव शिरस्य शब्दस्य शीर्षन् इति आदेशः। यदि तु तद्धितप्रत्ययः परतः नास्ति तर्हि तु अयमादेशो न भवति इत्यर्थः। सम्यक्। तत्र कथयति अग्रे शिरः आत्मनः इच्छति इत्यर्थे। एवं खलु। सुपात्मनः क्यचिति क्यच्, एवं खलु। नाम शिरस् इति शब्दात् क्यच् इति प्रत्ययः भवति। क्यचः य अवशिष्यते। समीचीनम्। शिरस् य। अयं यः य वर्तते क्यचः सकाशात् लब्धः, सः न तद्धितप्रत्ययः, सः तु कृतप्रत्ययः वर्तते, तृतीयाध्यायस्थः। एवं खलु। अस्माभिः अग्रे पठिष्यते। अतः सः तद्धितप्रत्ययः नास्ति। एवं खलु। कथयति नः केति नियमात् पदत्वाभावान् नरुत्वं। तत्र शिरस्य इति रूपं साध्यते। तस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति लट् इति पिशपि। शिरस्यति इति लट् लकारस्य प्रथमपुरुषस्य एकवचने इदं रूपं भवति। सम्यक्। तत्र शिरस्य इत्यवस्थायां नः के, एवं खलु, इत्यनेन सूत्रेण तत्र पदत्वाभावात् नाम तस्य पदत्वं नास्ति इति। तत्र नः के इत्यस्य अर्थः कः? नाम क्यचि परतः नकारान्तस्य एव पदत्वं भवति, नान्यस्य। एवं खलु। तत्र उच्यते नाम तस्य सूत्रार्थं यदि पश्यामः किमुच्यते? क्ये क्यच क्यं क्यशां सामान्यग्रहणं काशिकायाम् उच्यते। अथवा सिद्धान्तकौमुदीमेव पश्यामः क्यचि क्यङि च नान्तमेव पदं स्यात् नान्यत्। अत्र क्यच् परतः वर्तते, परन्तु ततः पूर्वं नान्तं नास्ति, सान्तं वर्तते, सकारान्तं वर्तते। समीचीनं। शिरस् इति। अतः तस्य पदसंज्ञा न भवति। पदसंज्ञा न भवति यदि, तर्हि तस्य पदत्वम् आश्रित्य ससजुषोरुः इत्यनेन तस्य ऋत्वमपि न भवति। सः सकारः तथैव तिष्ठति। अतः शिरस्य इति नामधातुः सिद्धः भवति। ततः लटि शिरस्यति रूपं भवति। अत्र अस्माकं विचारः कः? अत्र क्यचिति यः प्रत्ययः सः न तद्धितप्रत्ययः, तद्धितभिन्नप्रत्ययः इति कृत्वा यकारे प्रत्यये परतः सत्यपि तस्य य इत्यस्य नाम क्यचः सकाशात् लब्धः यः य, तस्य य इत्यस्य अतद्धितत्वात् प्रकृते शिरस् इत्यस्य शब्दस्य स्थाने शीर्षन् इति आदेशो न भवति, यथा शीर्षण्यः इति अस्माभिः कृतः। अन्यथा शीर्षण्यति इति अनिष्टं रूपं भवति स्म। अपेक्षितं तु शीर्षस्यति इत्येव क्रियापदं। तिङन्तं रूपम् इदमेव अपेक्षितमिति भावः। सम्यक्।
इति एतावान् विशेषः तत्र शरीरावयवाद्यते इत्यत्र ये च तद्धिते इत्यत्र च भवति। समीचीनम्। इदानीं तत्र वार्तिकं वर्तते, तद् वयं पठामः। वार्तिकं च इत्थं वर्तते। वा केशेषु इति, तत्र वा इति औययपदं भवति, केशेषु इति सप्तम्यन्तं पदं भवति। केश इति शब्दस्य सप्तमीविभक्तेः बहुवचनान्तं रूपं भवति। समीचीनम्। वार्तिकस्य अर्थः उच्यमानः वर्तते व्याख्यात्रा, तत् पश्यन्तु। केशेषु वाच्येषु यः यकारादिः तद्धितः तस्मिन् परे शिरसः शीर्षन्नादेशो वा स्यादित्यर्थः। एवं खलु? केशेषु वाच्येषु यः यकारादिः तद्धितः, केशाः वाच्याः भवेयुः, यकारादिः तद्धितः प्रत्ययः यः, सः यदि परतः भवति, कस्मात् शिरसि इति शब्दात्, तर्हि शीर्षन् इति आदेशः विकल्पेन वक्तव्यः। एकस्मिन् पक्षे भवति, अपरस्मिन् पक्षे न भवति इत्यर्थः। समीचीनम्। अतः तत्र रूपद्वयं दत्तं मूले, पश्यन्तु। शीर्षण्याः शिरस्या वा केशाः इति। एवं खलु? तर्हि तदेव अस्माकं शिरसः कृते हितकारिणः इति, नाम हिताः एते केशाः वर्तन्ते। एवं खलु? नाम यैः अस्माकं मुखसौन्दर्यं शरीरसौन्दर्यं च दृश्यते, शिरसः सौन्दर्यं दृश्यते, तादृशाः एते केशाः शीर्षण्याः शिरस्याः वा वर्तन्ते। तर्हि तत्र शिरसि इति शब्दात् यत् प्रत्ययः, एवं खलु? केन? शरीरावयवाद्यत् इत्यनेन एव खलु वक्तव्यः यत् इति प्रत्ययः। ततः शिरसि इत्यस्य शब्दस्य स्थाने शीर्षन् इति आदेशः एकस्मिन् पक्षे, शीर्षन् या शीर्षण्य णत्वं च भवति। ततः जसि सति शीर्षण्याः इति रूपं सिद्धं भवति। पक्षे सः आदेशः न भवति इति कृत्वा शिरस्य इति रूपं तथैव तिष्ठति। जसि सति बहुवचने शिरस्याः इति रूपं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। अग्रिमं वार्तिकं पश्यामः। अग्रे वार्तिकं वर्तते एवं। व्याख्याता तत्र कथयति प्रसङ्गादः, दः इति जातमस्ति, तत् सम्यक् कर्तव्यं। भवतां पुस्तके यदि सम्यक् अस्ति तर्हि चिन्ता नास्ति। दाः इति कर्तव्यं। प्रसङ्गादाः किम्? अचीति। मूले पश्यन्तु, वार्तिकमस्ति। अचिशीर्ष इति वाच्यम्। अचिति, अचि इत्यस्य सप्तमीविभक्तेः एकवचनान्तं वर्तते। शीर्ष इति प्रथमान्तं वर्तते विधीयमानम्। इति अव्ययं वाच्यमिति प्रथमान्तं नपुंसकलिङ्गे। समीचीनं। कः वार्तिकस्य अर्थः इति चेत् तत्र अजादिः प्रत्ययः यदा परतः भवति, कस्मात्? शिरस् इति शब्दात्। सम्यक्। तदा शिरस् इत्यस्य शब्दस्य स्थाने शीर्ष इति आदेशः वक्तव्यः इत्यर्थः। समीचीनं। तदेव मूले अर्थः उक्तः एव। अजादौ तद्धिते शिरसः शीर्षादेशः इति। शीर्ष इति अकारान्तः आदेशः वर्तते। शीर्षन् इति तु नकारान्तः इति वयं जानीमः। समीचीनं। तत्र उच्यते स्थूलशिरस इदं स्थूलशीर्षम्। शिरसः इदम् इत्यस्मिन् अर्थे तत्र स्थूलशिरस् इत्यस्मात् शब्दात् अणप्रत्ययः भवति। एवं खलु? तस्येदम् इत्यनेन। अतः तत्र आदिवृद्धिः भवति। स्थूल ततः पूर्वम् अत्र तदेव इति यद् वार्तिकं वर्तते, अचिशीर्ष इति वाच्यम् इत्यनेन सूत्रेण तत्र शिरसशब्दस्य, स्थूलशिरस् इत्यत्र शिरसशब्दः यः सकारान्तः, तस्य स्थाने शीर्ष इति आदेशः क्रियते। अतः स्थूलशीर्ष
अण आदिवृद्धिः स्थौलशीर्ष अ अलोपः यस्य चैत्यनेन स्थौलशीर्ष स्थौलशीर्षसु पूर्वरूपं च विधाय स्थौलशीर्षम् इति रूपं भवति तत्र सिद्धम्। समीचीनम्। अस्मिन् नाम प्रसङ्गवशादिदं वार्तिकम् उक्तं, यद्यपि अत्र हितार्थः नास्ति, परन्तु शिरश्शब्दविषये चर्चा जायमाना अस्ति इति कृत्वा अत्रैव अस्यापि वार्तिकस्य उपन्यासं करोमि इति दीक्षितवर्येण अत्रैव इदं वार्तिकं लिखितं। समीचीनं। ततः अग्रे अस्मिन् वार्तिके तु एतावानेव विशेषः। अग्रे सूत्रं वर्तते, सूत्रं वयं पठामः। सूत्रं च इत्थं खलयवमाशतिलवृषब्रह्मणश्च इति। सम्यक्। तत्र सूत्रे द्वे पदे स्तः खलयवमाशतिलवृषब्रह्मणः च इति अपरं पदं। प्रथमं पदं खलयवमाशतिलवृषब्रह्मणः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। कथं विग्रहः इति चेत् खलश्च यवश्च माषश्च तिलश्च वृषश्च ब्रह्म च खलयवमाशतिलवृषब्रह्म समाहारद्वन्द्वः वर्तते, अतः एकवचनं नपुंसकलिङ्गं च। तस्मात् खलयवमाशतिलवृषब्रह्मणः च च इति तत्र अव्ययपदं भवति। सम्यक्। प्रकृतसूत्रं प्रति तस्मै हितम् औत्सर्ग्य अपि च यत् इति अनुवर्तते शरीरावयवाद्यति इत्यस्मात्। एवं खलु। ततः किमित्युच्यते, इतः प्राक्तनं सूत्रमस्माभिः शरीरावयवाद्यत् इति पठितं खलु। का सूत्रसङ्ख्या? षष्ठी, सप्तमी एषा सूत्रसङ्ख्या, नाम सप्तमम् इदं सूत्रम्। आं तर्हि च ग्रहणसामर्थ्यात् यतः अत्र स्वीकारः कर्तव्यः, यत् प्रत्ययस्य इति भावः। अस्तु। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अत्र अनुवर्तते। सम्यक्। व्याख्यातारं पश्यन्तु। सूत्रार्थं कथयन्नस्ति। किं कथयति सूत्रार्थकरणवेलायाम् इति द्रक्ष्यामः। कथयति खलादिभ्यः चतुर्थ्यन्तेभ्यः। एवं खलु। नाम खलादयः अस्मिन् सूत्रे ये पठिताः, खल यव माष तिल वृष ब्रह्मन् एते षट् शब्दाः ये पठिताः, तेभ्यः अपि कीदृशेभ्यः? चतुर्थ्यन्तेभ्यः। यतः तस्मै हितम् इत्यस्य तत्र अनुवर्तनं भवति खलु, चतुर्थ्यन्तस्य तस्मै इत्यस्यापि हितम् इत्यर्थे, तस्मै हितम् इत्यस्मिन् अर्थे। सम्यक्। यत् स्यादित्यर्थः, यत् इति प्रत्ययो भवति इति अर्थः। सम्यक्। तत्र क्रमशः उदाहरणानि दत्तानि वर्तन्ते। किं? खलाय हितं खल्यम् इति आदौ दत्तं वर्तते। सम्यक्। खलः नाम तदेव शुष्कधान्यानां परिष्कारस्थलं, परिष्कारभूमिविशेषः, भूभागविशेषः खलिहान् इति वदामः हिन्द्याम्। अस्तु। तर्हि तत्र खलादिचतुर्देभ्यः हितमित्यर्थे यत् स्यात् इत्युक्तमेव। प्रथम उदाहरणं खलाय हितं खल्यम्। अग्रे यव्यं। कथं विग्रहः? यवाय हितं यव्यम्, अथवा यवेभ्यो हितं यव्यं, माषेभ्यो हितं माष्यं, तिलेभ्यो हितं तिल्यम्। एवं खलु। वृषेभ्यो हितं वृष्यं, ब्रह्मणे हितं ब्रह्मण्यम्। एवं खलु। सर्वत्रापि तत्तत् शब्दात् यत् प्रत्ययः वर्तते तावदेव। यति सति तत्र टिलोपः न, एवं यति सति तत्र एवं यस्येति चैत्यनेन अलोपः। क्व खलशब्दे विद्यमानस्य अकारस्य, यवशब्दे विद्यमानस्य अकारस्य, माषशब्दे, तिलशब्दे, वृषशब्दे च विद्यमानस्य अकारस्य
लोपः यस्य च इत्यनेन। अतः कल्यं, यव्यं, माष्यं, तिल्यम् इत्यादीनि रूपाणि सिद्ध्यन्ति। वृष्यम् इति च। तत्र एतेषां शब्दानां विषये ईषदुच्यमानं वर्तते। व्याख्यात्र पश्यन्तु किं कथयति इति चेत् वृषशब्दोऽत्र अकारान्त एव गृह्यते। वृषशब्दः अत्र अकारान्तः एव गृह्यते, न तु नकारान्तः। नाम वृषण् इति शब्दः नास्ति, वृषन् इति शब्दः नास्ति। तेन वृषणे हितम् इति वाक्यमेव। अतः वृषणे हितम् इति वाक्यमेव तत्र वक्तव्यं। तत्र नकारान्तस्य अस्मिन् सूत्रे ग्रहणं नास्ति। अग्रे कथयति ब्रह्मन् शब्दः ब्राह्मणवाची एव गृह्यते। एवं खलु, ब्राह्मणार्थेपि ब्रह्मन् शब्दः उपयुज्यते। कथयति न तु वेदादिवाची, वेदवाचकः नास्ति, ईश्वरवाचकः नास्ति। वेदः नाम ईश्वरः। कथयति तेन ब्रह्मणे वेदाय हितम् इति वाक्यमेवेति भाष्ये स्पष्टं। ब्रह्मणे हितं ब्रह्मण्यम् इति न भवति, तत्र वाक्यमेव वक्तव्यं, ब्रह्मणे वेदाय हितं। समीचीनं। भाष्ये उक्तं वर्तते। ब्रह्मण्यम् इत्यत्र विशेषं कथयति व्याख्याता। ब्रह्मण्यम् इत्यत्र ये चाभावकर्मणो इति प्रकृतिभावान्नटिलोपः। एवं खलु, ब्रह्मन् इति शब्दात् यत् प्रत्यये परतः नस्तद्धित इत्यनेन टिलोपः खलु प्राप्तो भवति। परन्तु सः टिलोपः यथा न स्यात् तदर्थं ये चाभावकर्मणः इत्यनेन सूत्रेण तत्र प्रकृतिभावः उच्यते। सति तु प्रकृतिभावे टिलोपो न भवति। समीचीनम् इति। अन्यदपि किमपि उच्यते, चाद्रथ्या। वस्तुतः यत्तु गतसूत्रात् लभ्यते एव, यत् प्रत्ययः, परन्तु चकारग्रहणस्य प्रयोजनान्तरम् अत्र वर्तते, तदुच्यमानं वर्तते। तदपि पश्यामः। किं कथयति चाद्रथ्या न चकारस्य अनुक्तसमुच्चयार्थत्वादिति भावः। नाम यः शब्दः अत्र नापि उक्तः सूत्रे, तस्य अनुक्तस्यापि समुच्चयार्थं प्रयोगवशात्, सर्वस्यापि यस्य कस्यापि वयं अत्र ग्रहणं न कर्तुं शक्नुमः। प्रयोगवशात् तस्यापि अत्र अन्तर्भावं कृत्वा वयं यत् प्रत्ययं कर्तुं शक्नुमः। यतः रथाय हिता रथ्या, अथवा रथाय हितं रथ्यं, रथाय हितः रथ्यः इत्यादीनि रूपाणि अपि भवितुम् अर्हन्ति। रथशब्दादपि तत्र यत् प्रत्यये सति तस्मै हितम् इत्यस्मिन् अर्थे अस्माभिः रूपाणि साधयितुं शक्यन्ते। प्रकृतिस्त्रीलिङ्गे रथ्या इति रूपं तत्र साधितं वर्तते। सम्यक्। ततः तत्र सूत्रम् आरभ्यते। सूत्रं वर्तते एवम्, अजाविभ्यां थ्यन्। गतसूत्रे एतावानेव विशेषः आसीत्। एवं, परन्तु एकम् उदाहरणम् अस्माभिः न दृष्टं खलयवमाश इति सूत्रादपि पूर्वं। नैव दृष्टं खलु, स्थौलशीर्षमिति दृष्टं। सम्यक् सम्यक् दृष्टं, सर्वं न, किमपि न त्यक्तं, सर्वं दृष्टम्। अहमेव भ्रान्तः। आम्, अग्रे सूत्रं वर्तते अजाविभ्यां थ्यन्। तत्र अजाविभ्यामिति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः द्विवचनान्तं भवति। थ्यन् इति प्रथमान्तं भवति। अजा च अविश्च अजावि ताभ्याम् अजाविभ्याम् इत्येवं रीत्या विग्रहो भवति। थ्यन् इति प्रथमान्तं पदं विधीयमानं भवति। तदेव व्याख्याता अपि कथयन्नस्ति, अजश्च अविश्चेति द्वन्द्वः इति। समीचीनं। तर्हि प्रकृते तस्मै हितम् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतेषां च पदानाम् अनुवर्तनं भवति। सूत्रार्थः तत्र कर्तव्यः वर्तते। तत्र नाम मूले तु यद्यपि सूत्रार्थः न दृश्यते, साक्षात् उदाहरणम् उक्तमस्ति, परन्तु अस्माभिः अत्र सूत्रार्थः कर्तव्यः। तस्मै हितम् इत्यस्मिन् अर्थे अजा इति चतुर्थ्यन्तात्, अवि इति चतुर्थ्यन्तात् च शब्दात् यत् इति प्रत्ययो भवति। नैव, थ्यन्, अत्र तु अपवादः अस्ति आरब्धः। थ्यन् इति प्रत्ययो भवति। सम्यक्। तत्र
उदाहरणानि प्रदास्यन्ते, परन्तु मूले कथयति किमपि किं घित्वे अविशब्दस्य घित्वेपि, नाम अविशब्दस्य घित्वं वर्तते खलु, शेषोघ्यसखि, घित्वेपि अजाद्यदन्तम्, एवं खलु, द्वन्द्वे घी घी संज्ञकस्य पूर्वनिपातः भवति खलु, तथापि अजाद्यदन्तम् इत्यजशब्दस्य पूर्वनिपातः सत्यं घिसंज्ञकः अस्ति, परन्तु ततः तेन सह यदि अजाद्यदन्तशब्दः भवति तर्हि तस्य एव पूर्वनिपातो भवति। अतः अजा इति शब्दस्य पूर्वनिपातः वर्तते, न तु अवि इति घिसंज्ञकस्य इति भावः। सम्यक्। तत्र उदाह्रियते अजथ्या यूथिरिति, अजेभ्यः अजाभ्यः वा हिता इत्यर्थः। का अजथ्या यूथि, यूथि अर्थात् समूहः, तर्हि तत्र अज इति शब्दात् थ्यन् प्रत्ययः, थ्यनः थ्य अवशिष्यते, नकारस्य इति संज्ञा भवति, नितकरणं तु स्वरार्थं। थ्य अजाथ्य, आलोपनिमित्तं नास्ति परतः, अतः एवम् अजाथ्य इत्यवस्थायां तत्र कथयति, किं कथयति, लिङ्गविशिष्टपरिभाषया अजाशब्दादपि थ्यन्, आमामां मूले अजाशब्दः नास्ति, अजशब्दः वर्तते, अजश्च अविश्च अजावि, ताभ्याम् अजाविभ्यां, तर्हि अत्र अजा इति स्त्रीलिङ्गे विद्यमानमपि गृह्यते, कुतः, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति न्यायात्। अतः अजा अज अजा इति शब्दादपि थ्यन्नत्र भवति लिङ्गविशिष्टपरिभाषाद्वारा। ततः अजा इत्यस्य पश्यन्तु, सूत्रं पूर्वं पठितमस्ति अस्माभिः बहुव्रीहि प्रकरणे, तसिलादिष्वा कृत्वसुचः इत्यनेन पुंवदभावः भवति। अजा इत्यस्य स्थाने अज इति जायते पुंवदभावेन, अतः अजथ्य अजथ्य। तदनन्तरम् अत्र टाप् प्रत्ययः भवति, यथा यूथि इति स्त्रीलिङ्गे वर्तते, अतः टाप् विशेषे स्त्रीत्वविवक्षायां टापि सति अजथ्य अजथ्या इति रूपं सिद्धं भवति। एवमेव तत्र अविभ्यः हिता यूथिः सा अविथ्या भवति, अविशब्दार्थ्यन् प्रत्यये सति अन्यानि कारणानि सर्वाणि अपि पूर्ववत् अविथ्य अविथ्य टाप् अविथ्या, सुप्रत्ययः हल्ङ्गादिना सोर्लोपे सति अविथ्या इति रूपं सिद्धं भवति। व्याख्याता तत्र कथयति अविभ्यः हितम् इत्यर्थः स्त्रीत्वं लोकात्, नाम अत्र स्त्रीत्वं तु लोकात् भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अद्यतनपाठे तावत् एतावानेव विशेषः अत्र उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु छयद्विधिप्रकरणस्यास्य द्वितीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।